यानि दभूतानि समागतानि भूम्मानि वा यानि अन्तलिखे सव्येव भूता सुमना भवन्तु अथोपि सुनन्तु भासितम् तस्माहि हि भूता निशामेथ सभे मित्रं करोथ मानुषीयापजाय दिवा च रात्रौ च हरन्ति ये बलिं तस्माहि ने निरखथ अपमता यं किञ्चिवित्त इद बाहुरं वा सुवायं रत्नं पनीतं ननो समं अति तथा गतेन इदं विबुद्धे रत्नं प्रनीतम् एतेन सच्चेन सुवथि होतु खयं विरागं अमतं प्रणीतं यदजगाशक्यमुनि समाहितं न तेन धर्मेन समथि किञ्चित् इदं पिधं मे रतनं प्रनीतम् एतेन सच्चेन सुवथि होतु यं बुद्धसेटो परिवर्णयि शुचिं समाधिमानन्तरिकन्यमाहु समाधिना तेन समो न विजति इदं पिधं मे रतनं पनीतं एतेन सच्चेन सुवर्थि होतु ये पुग्गला अठशतं पसत्था चत्तारि एतानि युगानि हुन्ति ते दक्षिणया सुगतस्य सावका एते सुदीह्नानि महाफलानि इदं पि रतनं ये तेन साक्षेन होतु ये सुपयुक्ता मनसाधनेन निकामिनो गोतमशासनं हि ते पातिपाता अमतङ्गिगैः लद्दामुदा भुञ्जमाना इदं पिसङ्गे रतनं प्रणीतं एतेन सच्चेन सुवथिहोतु यथिन्दखिलो पठवींसितोषिया चतुर्भिते हि असम्पकं पियो तथोपमं सपुरिसं वदामि यो अर्यसच्चानि अवेच्य पश्यति इदं पि सङ्घे रतनं प्रणीतं एतेन तेन सच्चेन सुवधितु ये, ये अर्यसच्चानि विभावयन्ति गम्भीरपन्नेन सुदेशितानि किञ्चापि ते वन्ति भूषपमता न ते भवयन्ति इदं पि सङ्गे रतनं प्रणीतं एतेन सच्चेन सह वसदशनसम्पदाय तया सुधं मा जहिता भवन्ति शक्यदिट्ठिविचि किञ्चितं किञ्चित् चतुःपायैः च विपमोतो च चाभीठानानि अभुकातु इदं पि सङ्घे रतनं प्रनीतं एतेन सच्चेन होतु किञ्चापि शोकं मङ्करोति पापकम् कायेन वाचा उदचेतसा वा अभवो सोतस पटिच्छदाय उत्ता इदं पिसङ्घे रतनं पनीतं ये तेन सच्चेन सुवथि होतु वनपगुम्भे यथा पुषितगे गिम्हानमासे पठमस्मि गिह्मे तथूपमं धं वरङ्गदेशये निबाणगामिं परमं हिताय इदं पिबुद्धे रतनं पनीतम् येतेन सच्चेन सुवथि होतु वरो वरन्यु वरदो वराहरो अनुत्तरो धर्मवरं अदेशये इदं बुद्धे रतनं पनीतं येतेन सच्चेन सुवथि होतु खीनं पुराणं नवं नतिसम्भवं विरतचित्ता आयतिके भवस्मिन् ते खीनबीजा अविरुल्लिछन्दा निबन्ति धीरायथायं प्रदीपो इदं पि सङ्घे रतनं प्रणीतं ये तेन सच्चेन सुवथिहोतु यानिधभूतानि समागतानि भुम्मानि वा यानि वा अन्तलिखे तथागतं देवमनुष्यपूजितम् बुद्धं नमः होतु यानिध भूतानि समागतानि भूम्मानि वा अन्तलिखे तथा गतं देवमनुष्यपूजितं धम्मं नमः होतु यानि धभूतानि समागतानि भूम्मानि वा यानि वा अन्तलिखे तथा गतं देवमनुष्यपूजितं सङ्घं नमः साम होतु एतेन सच्च वज्रेन दुःखं विनशतु एतेन स चवाजेन सभयो विनशतु एतेन स चवाजेन सभरोगो विनसतु